निजदं श्यामर पञ्चस्वरिकरदेवो अभ्योगमदिद्योदिशमदिदित्यमदित्रजमध्यात्मं कामवाकरुणया नित्यासक्तते अवादिलोकं देवोरूपं सोत्तररूपं आराजस्कन्धे वायुस्कन्धानं युज्यति लोकम् अगाडिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आवस्कन्धिः वैद्युतस्कन्धानं युज्यति ज्योतिषम् अदादिविद्यम् आचार्यपूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यास्कन्धिः प्रवदनगुं संस्थानं विद्यति विद्यम् अदादिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्तिः प्रजननगुं संस्थानं विद्यति प्रजम् अदाद्यात्मम् अतराहणपूर्वरूपम् उत्तराहणोत्तररूपं वाक्सन्धिः जिह्वासन्धानं युज्यत्यात्मम् एतदसन्धीयते प्रजया पहुभिः ब्रह्मवर्चसेनात्माद्येन सुवर्गेण लोकेन यत्सम्भवां योगिष्ठरूपः सन्दोभ्यो ब्रह्मतसात् सम्भवुः समेन्दो मेधया अमृतस्य देवदानो भूयासं शरीरं मे विदर्शनं जिह्वा मे मधुमत्तमा कर्णाः